जनागर्भसम्भूतं वारणं ब्रह्मचारिणं दुष्टग्रहविनाशनं हनुमन्तुमास्महे राम सीता हनुमन्ता सीतारामा हनुमन्ता आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। नमो मारुतिं रामदूतं नमामि। नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजं नमः सूर्यकोटि समप्रभ नमो निर्विघ्नं गुरुवे देव सर्वकार्येषु सर्वतः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। यस्य सर्ववक्रात्याः भारतस्याः रक्षकं विघ्नन्ति सततकाय नमो वायुपुत्रं नमो सूर्यमित्रम् नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि। नमो वानरेशं नमो दिव्य